ओम श्री परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरागणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महेशानां च सर्वशः यो मामजन्मनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानसम्मोहाः क्षमा सत्यं धमः शमः सुखं दुःखं भवो भावः भयं च भयमेव च अहिंसा समता तुष्टिः सपोधानय्यशो यशः भवन्ति भावभूतानां मत्त एव पृथग्विदाः महर्षयः सप्त पूर्वे चत्वारो मनवस्थिता मद्भावा मानसा जाताः येषां लोकहिमां प्रजाः एतां विभूतियोगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वप्रवर्तते इति मत्वा भजन्ते मां बुधा भावा समन्विताः मच्चित्ता मद्गता प्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् ददामि बुद्धियोगन्तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजन्तमम् नाशयाम्यात्मद्भावस्तः ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् अधिदेवमजं विभुम् आहुस्तां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्रुत्वं मन्ये यन्मामं वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवानदानवः स्वयं एवात्मनात्मानं वेत्तत्वं पुरुषोत्तमा भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकाम् इमां त्वं व्याप्य तिष्ठति कथं विद्यामहं योगिं त्वं तदा परिचिन्तयन् केषु च भावेषु चिन्तोऽस्मि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिः शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि
दिव्याह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मगुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरक्षसां वसूनां पावकश्चास्मि मेरुः शिखरिणामहं पुरोदासाञ्च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मैकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि मामोद्भृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानां महं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसाहसम् पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादाश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः भवतामस्मि रामः शत्रुभृतां वहम् पवनः भवतामस्मि रामः शत्रुभृतामहम् झषाणां मकरश्चास्मि श्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मा विद्यानां वादः प्रवदतामहम् अक्षराणाम् अकारोऽस्मि द्वन्द्वः सामासिकच्चसा अहमेवाक्षयः कालः धाताहं विश्वतो मुखः मृत्योः सर्वहरश्चामम् उद्भवश्च भविष्यताम् कीर्तिश्रीवाक्षनारीणां श्रुतिर्मेधा धृतिक्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहम् अमृतानां कुसुमाकरः धूतं छलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जया मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो धमयतामस्मि नीतिरस्मि जिगीषिताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम्
यश्चापि सर्वभूतानां बीजं तह मम बीजं तदहमर्जुन न तदस्ति विना यत्सान् मया भूतं चराचरं नान्तोऽस्मि मम दिव्यानां विभूतीनां परन्तप एष तुद्धेशतः प्रोक्तः विभूतिर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृष्णम् आकाङ्क्षेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। श्रीपरमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितम् यत्त्वयोक्तौ वचस्तेन मोहोऽयौ विगतो मम भवाप्यहौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्त्वः कमलपत्राक्षा माहात्म्यामपि चाव्ययम् एतमेतद्यथात्वम् एतमेतद्यथात्वम् आत्मानं परमेश्वरः द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोतसहस्रशः पश्य मे पार्थरूपाणि शतशोत्थसहस्रशः नानाविधानि दिव्यानि नानावर्णानि कृतीनि च पश्यादित्या वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्चाच्छर्याणि भारत इहैकस्तं जगत्कृष्णं पश्चाद्य सचराचरम् मम देहे गुडाकेशा यच्छान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् यो तथा राजन् महायोगेश्वरो हरिः एवमुक्तो ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवस्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यामालाम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि बाह्यसदृशी सा स्यात् भाष्यस्त
भाषस्तस्य महात्मनः तत्रैकस्थं जगत्कृष्णं प्रविभक्तमनेकदा अपश्यद्देवदेवस्य शरीरे पाण्डवस्थदा ततः सा विस्मयाविष्टः हृष्टरोमा धनञ्जय प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषीञ्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्र नेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तन्न मध्यन्न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटनङ्गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां धुर्निरीक्षं समन्ता दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परन्निधानम् त्वयव्ययः शाश्वतो धर्मगुप्ताः सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं परन्तम् पृथिव्यूरिमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपसमग्रमन् दृष्ट्वाद्भुतं रूपमग्रन्थवेदं लोकत्रयं प्रव्यतितं महात्मन् अमीहि त्वं सुरसङ्गा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्तीति त्वामहर्षि सिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्पलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनौ मरुतश्चोष्मपाश्वा गन्धर्वयक्षा सुरसिद्धसङ्गाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्र नेत्रं महाबाहो बहुबाहुरुपादं बहोदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकां प्रव्यतितास्तथाहम् नभश्वं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वं प्रव्यतितान्तरात्मा धृतिं न विन्धामि शमं च विष्णो दंश्राकरालानि च ते मुखानि दृष्टैव काला स्नलसन्निभानि दिशो न जानेन लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवाव निपालसङ्गैः भीष्मो द्रोणसूतपुत्रास्तथासौ सहात्म्यैरपि योधमुखैः वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि
केचिद्विलग्नाः दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतंगाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः स्तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसे ग्रसमाना समन्ताः लोकान् समग्रा वदनैर्जलब्धिः तेजोभिरापूर्य जगत्समग्रम् वासस्त्वोग्राः प्रतिपन्ति विष्णु आख्याहि भवानुग्ररूपः नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि क्षयप्रवृद्धो लोकान् समावर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात् मुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं मय्यैवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथा ज्ञानपि योधवीरान् मया तांस्त्वं जहिमा व्यतिष्ठाः युध्यस्य चेतासि रणे सपत्नान् संजय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यतेजा रक्षांसि भीतानि विदिशो श्रवन्ति सर्वे नमस्यन्ति च सिद्धगङ्गाः कश्चात्मतेन नमरेन्महात्मन् गरीयसे ब्रह्मणोऽप्याधिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणाः त्वमस्य विश्वस्य परन्निधानम् वेत्तासि वेद्यं च परं च धाम त्वया तथो विश्वमनन्तरूपम् वायुर्मोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वाः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् तदा प्रवृष्टतस्तेह नमोऽस्तु ते सर्वदा हेव सर्वा अनन्तवीर्य मितविक्रमस्त्वं सर्वं समप्नोषि ततोऽसि सर्वः सखेति मत्वा सखेति मत्वा
ये यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानन्तवेदम् मया प्रमादत् प्रणयेन वापि यच्चाहवः सार्था सत् यच्चाव यच्चावः सार्था सार्थामसत्क्रोसि विहारशय्याश् वि- विहारशय्यास्तनभोजनेषु एकोत्तपा एको तवाप्यच्युत तत्समक्षम् तत्क्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽभ्यसदिक कुतो न न त्वत्समोऽसभ्यधिकः कुतोऽन्यः लोकत्रयाप्यप्रतिमप्रभावाः तस्मा प्रणम्य प्रणिधाय कायं प्रसादये त्वाममीशमीढ्यम् पितेव पुत्रस्य सखेव सख्युः प्रियप्रियार्यसि देवसूढुम् अदृष्टपूर्वम् हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपम् प्रसीद देवेश जगन्निवास किरीटनङ्गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितामात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञात् येनैर्न दानैः न च क्रियाभिर्तपोभिरुग्रैः एवं रूपं शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा मा ते ऋता मा च विमूढभावः दृष्ट्वा रूपं घोरमिदृङ्गमेदम् व्यपेतभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रवश्य इत्तर्जुनौ ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च पीठमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं न जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाह्यस्य रूपस्य नित्यं न दर्शिना काङ्क्षिणः नाहौ वेदैर्न तपसा न दानेन न चेज्जया शक्यं एवं विदौ द्रष्टुं दृष्टुवानसि माय्यताः भक्त्या त्वनन्यया शक्यः अवमेव विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्परमं मत्कृन् मत्परम परमानः मत्कृन् मत्परमन् परमः मद्भक्ता सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु
ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। श्रीपरमात्मने नमः। अथ द्वादशोऽध्यायः। भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता मे भक्तास्त्वां पर्युपासते ये चापेक्षरमव्यक्तम् तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्दिश्यम् अव्यक्तं पर्युपासते सर्वत्र मगमचिन्त्यं च कूटस्थमचलं ध्रुवम्। सन्नियम्येन्द्रियाग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोदधिकरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ताः स्मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितश्चेतसाम्। मय्येव मनः दस्त्वः मयि बुद्धिं निवेशय निव निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततोह मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासाम् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागं त्यागान्त त्यागान्तञ्चिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखं क्षमे सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मध्यस्थः स मे प्रियः। यस्मान्नो द्विजिते लोकानो द्विजिते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च स मे मुक्तो यश्च मे प्रियः। अनपेक्षश्च्युतिर्दक्षाः उदासीनो गतव्यतः सर्वारम्भः परित्यागी यो मद्भक्तः स मे प्रियः। यो न रुष्टति न द्वेष्टि शोचति न यो न दृष्टति न द्वेष्टि न शोचयति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्य स प्रमे भक्तिमान्य स मे प्रियः। समौ शत्रौ च मित्रे च तथा मानापमानयो शीतोष्णो सुखदुःखेषु
शीतोष्ण सुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो हेनु केनचित् अनिकेतः स्थिरं मतिः भक्तिमान् मे प्रियो नरः एतद्धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धादानमत्परः भक्तास्तेतीव मे प्रियः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु योगशास्त्रे श्री ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः।